श्रीमन्नारायणीयं दशकं 20 प्रियव्रतस्य प्रियपुत्रभूताम् आग्नेयीन्द्रराजादुदितो हिनाभिः त्वां दृष्ट्वा निष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवानः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रिया यामत मेरुदेव्यां त्वमंशतो भूर्वृषभाभिदानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृति राज्यभारं निदायनाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन् निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्ष कृतादमर्षात् ववर्षनास्मिन् न जना बवर्षे यदा तथा त्वं निजयोगशक्त्या स्ववर्षमेनद् व्यदधा सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अतोद्वहन् आत्मरताक्षयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वित मुक्तिमार्गं स्वयं गतः पारमहंस्य वृद्धिम् अदाझडोन्मत्त पिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्म रसाभिलीनः शयुवृतं गोमृगकाकचर्यां चिरं चरन्नाभ्य परं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ श्री हरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोटानिक्करे भगवति अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिल गुरो भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा।